भगवते वासुदेवाय श्रीमद्भागवत महात्म्यम। अथ पंचमोऽध्यायः। सूत उवाच पितर्युपरते तेन जननी ताडिता भृशं क्व वित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत् इति तद्वाक्य संत्रासाद् जनन्या पुत्र दुःखतः कूपे पातः कृतो रात्रौ तेन सा निधनं गता। गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः। धुन्धुकारी गृहे तिष्ठत् पञ्चपण्यवधूवृतः अत्युग्रकर्मकर्ता च तत्पोषणविमूढधीः। एकदा कुलटास्तास्तु भूषणान्यभिलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततश्च संहृत्य वित्तं वेश्म पुनर्गतः। ताभ्यो यच्छत्सु वस्त्राणि भूषणानि कियन्ति च। बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यसौ नित्य मतो राजा ग्रहीष्यति। वित्तं हित्वा पुनश्चैनं मारयिष्यति निश्चितम्। अतोऽर्थगुप्तये गूढ मस्माभिः किं न हन्यते निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् इति तानिश्चयं कृत्वा सुप्तं सम्बध्य रश्मिभिः। पाशं कण्ठे निधायास्य तन्मृत्युमुपचक्रमुः। त्वरितं न ममारासौ चिन्तायुक्तास्तदाभवन् तप्ताङ्गारसमूहाश्च तन्मुखे हि विचिक्षिपुः। अग्निज्वालातिदुःखेन व्याकुलो निधनं गतः। तं देहं मुमुचुर्गर्ते प्रायः साहसिकाः स्त्रियः। न ज्ञातं तदरहस्यं तु केनापीदं तथैव च। लोकैः पृष्टा वदन्ति स्म दूरं यातः प्रियो हि नः। आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः। स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्बुधः। विश्वासे यः स्थितो मूढः स दुःखैः परिभूयते। सुधामयं वचो यासां कामिनां रसवर्धनं हृदयं क्षुरधाराभं प्रियः को नामयोऽसि तां। संहृत्य वित्तं तायाताः कुलटा बहुभर्त्रिकाः। धुन्धुकारी बभूवाथ महान् प्रेतः कुकर्मतः। वात्यारूपधरो नित्यं धावन् दश दिशोऽन्तरं। सीतातपपरिक्लिष्टो निराहारः पिपासितः। न लेभे शरणं क्वापि हा दैवेति मुहुर्वदन्। कियत्कालेन गोकर्णो मृतं लोकादबुध्यत। अनाथं तं विदित्वैव गया श्राद्धमचीकरत्।
यस्मिंस्तीर्थे तु संयाति तत्र श्राद्धमवर्तयत्। एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान्। रात्रौ गृहाङ्गणे स्वप्तु मा गतो लक्षितः परैः। तत्र सुप्तं स विज्ञाय धुन्धुकारी स्वबान्धवं निशीथे दर्शयामास महारौद्रतरं वपुः। सकृन्मे सह सकृद्धस्ति सकृच्च महिषो भवत्। सकृदिन्द्रः सकृच्चाग्निः पुनश्च पुरुषो भवत्। वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः। अयं दुर्गतिकः कोऽपि निश्चित्याथ तमब्रवीत्। गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामि मां। किं वा प्रेतः पिशाचो वा राक्षसोऽसीति शंसनः। सूत उवाच एवं पृष्टस्तदा तेन रुरोदोच्चैः पुनः पुनः। असक्तो वचनोच्चारे संज्ञामात्रं चकारः। ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयत्। तत्सेकहतपापोऽसौ प्रवक्तुमुपचक्रमे। प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्धुकारीति नामतः। स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया। कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः। लोकानां हिंसकः सोऽहं स्त्रीभिर्दुःखेन मारितः। अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहम्। वाताहारेण जीवामि दैवाधीनफलोदयात्। अहो बन्धो कृपासिन्धो भ्रातर्मामाशु मोचय। गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथाब्रवीत्। गोकर्ण उवाच त्वदर्थं तु गयापिण्डो मया दत्तो विधानतः। तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत्। गयाश्राद्धान्न मुक्तिश्चे दुपायो न परस्त्विह। किं विधेयं मया प्रेत तत्त्वं वद सविस्। प्रेत उवाच गयाश्राद्धसतेनापि मुक्तिर्मे न भविष्यति। उपायमपरं कञ्चित् त्वं विचारय साम्प्रतम्। इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः। शतश्राद्धैर्न मुक्तिश्चे दशाध्यं मोचनं तव। इदानीं तु निजं स्थान मा तिष्ठ प्रेतनिर्भयः। त्वन्मुक्तिसाधकं किञ्चि दाचरिष्ये विचार्य च। धुन्धुकारी निजस्थानं तेनादिष्टस्ततो गतः। गोकर्णश्चिन्तयामास तां रात्रिं न तदध्यगात्। प्रातस्तमागतं दृष्ट्वा लोकाः प्रीत्या समागताः।
तत्सर्वं कथितं तेन यज्जातं च यथा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन् पश्यन्तः शास्त्रसंशयान् ततः सर्वैः सूर्यवाक्यं तन्मुक्तौ स्थापितं परं गोकर्णः स्तम्भनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकम् तच्छ्रुत्वा दूरतः सूर्यः स्फुटमित्यभ्यभासत श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु इति सूर्यवचः सर्वैर्धर्मरूपं तु विश्रुतं सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामाज्जनाययुः पङ्गुवन्धवृद्धमन्दाश्च तेऽपि पापक्षयाय वै समाजस्तु महान् जातो देवविस्मयकारकः यदैवासनमास्थाय गोकर्णो कथयत्कथां सप्रेतोऽपि तदा यातः स्थानं पश्यन्नितस्ततः सप्तग्रन्थियुतं तत्र पश्यत्कीचकमुच्छ्रितं तन्मूलच्छिद्रमाविश्य श्रवणार्थं स्थितो ह्यसौ वातरूपी स्थितिं कर्तु मशक्तो वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्ट माख्यानं धेनुजो करोत् दिनान्ते रक्षिता गाथा तदा चित्रं बभूवः वंशैकग्रन्थिभेदोऽभूत् सशब्दं पश्यतां सतां द्वितीयेऽह्नि तथा सायं द्वितीयग्रन्थिभेदनं तृतीयेऽह्नि तथा सायं तृतीयग्रन्थिभेदनम् एवं सप्तदिनैश्चैव सप्तग्रन्थिविभेदनं कृत्वा स द्वादशस्कन्धश्रवणात् प्रेततां जहौ दिव्यरूपधरो जातस्तुलसीदाममण्डितः पीतवासाघनश्यामो मुकुटीकुण्डलान्वितः न नाम भ्रातरं सद्यो गोकर्णमिति चाब्रवीत् त्वयाहं मोचितो बन्धो कृपया प्रेतकस्मलात् धन्या भागवती वार्ता प्रेतपीडाविनाशिनी सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते अस्माकं प्रलयं सद्यः कथा चेयं करिष्यति आर्द्रं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिः कृतं
श्रवणं विदहेत् पापं पावकः समिधो यथा अस्मिन् वै भारते वर्षे सूरिभिर्देव संसदि अकथाश्राविणां पुंसां निष्फलं जन्म कीर्तितम् किं मोहतो रक्षितेन सुपुष्टेन बलीयसा अध्रुवेण शरीरेण शुकशास्त्रकथां विना अस्थिस्तम्भं स्नायुबद्धं मांसशोणितलेपितं चरमावनद्धं दुर्गन्धं पात्रं मूत्रपुरीशयोः जराशोकविपाकार्तं रोगमन्दिरमातुरं दुष्पूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं कृमिबिड्भस्मसंज्ञान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतोऽयं साधयेन्न हि यत्प्रातः संस्कृतं चान्नं सायं तच्च विनश्यति तदीयरससम्पुष्टे कायिका नाम नित्यता सप्ताहश्रवणान् लोके प्राप्यते निकटे हरिः अतो दोषनिवृत्त्यर्थ मेतदेव हि साधनम् बुद्बुदा इव तो येषु मशका इव जन्तुषु जायन्ते मरणायैव कथाश्रवणवर्जिताः जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किं तदा चित्त ग्रन्थिभेदः कथाश्रवात् भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि सप्ताहश्रवणे कृते संसारकर्दमालेप प्रक्षालनपटीयसि कथातीर्थे स्थिते चित्ते मुक्तिरेव बुधैः स्मृता एवं ब्रुवति वै तस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरद्दीप्तिमण्डलं सर्वेषां पश्यतां भेजे विमानं धुन्धुलीसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मलाः आनीतानि विमानानि न तेषां युगपत् कुतः श्रवणं समभागेन सर्वेषामिह दृश्यते फलभेदः कुतो जातः प्रब्रुवन्तु हरिप्रियाः हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वैर्न तथा मननं कृतं फलभेदस्ततो जातो भजनादपि मानद सप्तरात्रमुपोष्यैव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्थिरचित्ते कृतं भृशम्।
अदिढं च हतं ज्ञानं प्रमादेन हतं श्रुतं संदिग्धो हि हतो मंत्रो व्यग्रचित्तो हतो जपः अवैष्णवो हतो देशो हतं श्राद्धमपात्रकं हतमश्रोत्रिये दान मनाचारं हतं कुलं विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषजयश्चैव कथायां निश्चला मतिः एवमादिकृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवं गोकर्ण तव गोविन्दो गोलोकं दास्यति स्वयम् एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनाः श्रावणे मासि गोकर्णः कथामूचे तथा पुनः सप्तरात्रवतीं भूयः श्रवणं तैः कृतं पुनः कथासमाप्तौ यज्जातं श्रूयतां तच्च नारद विमानैः सह भक्तैश्च हरिराविर्बभूवः जयशब्दा नमः शब्दास्तत्रासन् बहवस्तदा पाञ्चजन्यध्वनिं चक्रे हर्षात्तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्य करोत्स्वसदृशं हरिः श्रोत्रीनन्यान् घनश्यामान् पीतकौसेयवाससः किरीटिनः कुण्डलिनस्तथा चक्रे हरिः क्षणात् तद्ग्रामे ये स्थिता जीवा आश्वचाण्डालजातयः विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकं गोपवल्लभम् कथाश्रवणतः प्रीतो निर्ययौ भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण सङ्गताः तथा कृष्णेन ते नीता गोलोकं योगिदुर्लभं यत्र सूर्यस्य सोमस्य सिद्धानां न गतिः कदा तं लोकं हि गतास्ते तु श्रीमद्भागवतश्रवात् ब्रूमोद्रते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथासु सञ्चितम् कर्णेन गोकर्णकथाक्षरो यैः पीताश्च ते गर्भगता न भूयः वाताम्बुपर्णा सनदेहशोषणैस्तपोभिरुग्रैः चिरकाल संचितैः योगैश्च संयान्ति नतां गतिं वै सप्ताहगाथा श्रवणेन यान्ति याम् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः
चित्रकूटस्थो ब्रह्मानन्दपरिप्लुतः आख्यानमेतत् परमं पवित्रं श्रुतं सकृद् वै विदहेदघौघम् श्राद्धे प्रयुक्तं पितृतृप्तिमावहेन् नित्यं सुपाठा दपुनर्भवं च। ओम जय जय श्री पद्म पुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये गोकर्ण मोक्ष वर्णनम नाम पंचमोध्याय श्री कृष्णार्पणमस्तु।